श्रीगुरुभ्यो नमः। ओम श्री परमात्मने नमः। अथ षष्ठोऽध्यायः। नो मैडम। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः। श्रीमन्नारायणीयं we are studying of both. हाँ, that is why you have to mention whether it is Narayaniam, Saundari Lahari. ओम श्री परमात्मने नमः। अथ श्रीमन् अथ षष्ठोऽध्यायः। 1 minute, no? I will explain you. ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः. In Sanskrit, you should not use atha 2-3 times. Once is okay because adhyaya is the mentioning. So you say Om Shri Usually Paramatmane Namaha. in Srimad starting Bhagavad Gita atha षष्ठोऽध्यायः. श्रीमद् भगवद गीता अथ हाँ, षष्ठोऽध्याय। yeah, chant begin. ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अथ षष्ठोऽध्यायः। श्री भगवानुवाच अनाश्रितकर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न ह्यसन्न्यस्य संकल्पः योगी भवति कश्चन आरुरुक्षोर्मुनिर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा गिनीन्द्रियार्थेषु न कर्मष्वनुषज्यते सर्वसंकल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानम् आत्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य एवात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समालोष्टास्मकाञ्चनः सुहृन्मित्रारुदासीनमध्यतत्त्वेष्वबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रगसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः शुचौ देशे शुचौ देशे प्रतिष्ठाय स्थिरमासनमात्मनः स्थिरमासनमात्मनः प्रतिष्ठाप्य सारी बोलिए शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः शुचौ देशे प्रतिष्ठाय स्थिरमासनमात्मनः स्थिरमासनमात्मनः नात्युत्स्थितं नातिनीचं स
चैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यदचित्तेन्द्रियक्रियः उपविश्यासने युज्यात् योगात्मा योगात्मा विशु योगात् योगमात्मविशुद्धये योगमात् योगमात्मविशुद्धये का समं कायशिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानव दिशश्चानविलक्ष्य दिशश्चानविलक्ष्य समं कायशिरो ग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्. No problem, madam. At least you have tried. It's not easy to remember. This is all you have? No, I'll try two more. Yeah. 13? 13, 14. Okay, ma. Next week you can do more. Yeah, next week. Thank you very much. Yeah. All the best. Thanks. Namaste, Mahodaya. Namaste, sir. Namaste, Mahodaya. You can start whatever you know. Om Shri Paramatmane Namaha. Srimad Bhagavad Gita Atha Shashtodhyayah Atma Samyama Yogaha. Shri Bhagavanu Vacha Anasritah Karma Phalam Karyam Karma Karoti Yah Sasanyasi Cha Yogi Cha Naniragnirna Chakriyah Yam Sanyāsamiti Prahu Yogam Tam Vidhi Pandava Nahya Sanyasta Sankalpaha Yogi Bhavati Kaschana Arurukshor Munir Yogam Karma Karana Muchyate Yoga Rudhasya Tasyaiva Shamah Karana Muchyate यथा हिनेन्द्रियार्थेषु न कर्मस्वनुषज्जते सर्वसंकल्पसन्न्यासी योगी भवत् योगारूढस्तदोच्यते उद्धरेदात्मनात्मानम् आत्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः सुहृन्मित्रार्युदासीन मध्यस्तद्भेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः
नात्युच्छ्रितं नातिनीचं चैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जाद् योगमात्मविशुद्धये समं काय शिरोग्रीवं धारयन्नचलं स्थिरः संक्षेप्य संप्रेक्ष्य नासिकाग्रं स्वं प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् विगत प्रशान्तात्मा प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्य मनः संयम्य मत्परः मच्चित्तः युक्त मनः संयम्य मच्चित्तः मनः संयम्य मच्चित्तः युक्त इत्युच्यते युक्त आसीत मत्परः. You chanted very well all the other shlokas. Only this is giving you trouble. Yes, sir. 14th. प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्य मच्चित्तः युक्त आसीत मत्परः. Try, Mahodaya. Prashant, sir. I'll You try once again, sir. Try again. प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्य मच्चित्तः संयमच्चित्तः युक्त आसीत मत्परः. Correct. Yunjan. Next you want to try? I will stop, sir, here. Next time I will try. Next week you can chant. Huh? Very nice. You have practiced very well. Only one shloka you had trouble. Otherwise 13 you said very nice. Yes, sir. Okay, I am thorough up till 20, but there is some mistakes. Okay. No problem. It will go like this. Next week you can continue, Mahodaya. Thank you very much. Yeah. God bless you. Dhanyavad, sir. Shamala Bhagini. Namaste, Mahodaya. Very nice. Good morning. Chant, madam. Namaste, Mahodaya. Om Sri Paramatmane Namaha. Srimad Bhagavad Gita Atha Shashtodhyayah Atma Samyama Yogaha. Sri Bhagavanuvacha Anashrita Karma Palam Karyam Karma Karoti Yaha Sasanyasi cha yogi cha na niragnir na chakriyah yam sanyasamidhi praguho yogam tam vidhi pandava nahya sanyasta sankalpah yogi bhavati kaschana arurukshor muner yogam karma karana mucchate योगारूढस्य तस्यैव शमकारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्मस्वनुषज्जते सर्वसङ्कल्पसन्न्यासी योगारूढ तदोच्यते उद्धरेदात्मनात्मानम् आत्मानम् अवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेदात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः
युक्त उच्यते योगी समलोष्टाश्मकाञ्चनः सुहृन्मित्रार्युदासीनमत्यत्तद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्कुच्छ्रितं नाचिनीचं शैलाजिनकुशोदरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपवेश्यासने युञ्जात् योगमात्मविशुद्धये समं कायशिरो ग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभीः ब्रह्मचारी व्रते स्थितः मनसंयम्य मच्चित्तः युक्त आसीत् मत्परः युञ्जन् एवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां पत्संस्थामधिगच्छति नात्यश्नु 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 नात्यश्नतस्तु नात्यस् नात्यश्नतस्तु नात्यश्ननस्तु योगो no try नात्यश्नसस्तु योगोस्ति नात्यश्ना शाना नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चापि स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यथा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्तयुक्तुच्यते तदा यथा दीपो निवातस्तः नेगते चोपमा स्मृता योगिनो यतचित्तस्य युञ्जते युञ्जतो योगमात्मनः यत्रो परमते चित्तम् यत्रो परमते चित्तम् निरुद्धं योगसेवया यत्रो परमते चित्तम् निरुध्य योगसेवया यत्र शैवात्मनात्मानं योगी पश्यन्नात्मनि तुष्यति यत्रो परमते चित्तं निरुध्य योगसेवया यत्र चैवात्मनात्मानं पश्यत् आत्मनि तुष्यति सुखं कायं शिरो सुखमात्यन्तिकं यत्तद् सुखम् आप्यन्तिकं यत्तद् Madam, I think you chanted up to 18 very nice. You need practice for further. Yes, Miss. I practice up to 25. Oh, yeah, chant now. but struggling. Yatro Sukhamatyantikam yattad buddhigrahamatindriyam buddhigrahya. Yatro paramate chittam niruddham yoga sevaya yoga sevaya yatra
यत्र चैवात्मनात्मानं यत्र पश्यन् चैवात्मनात्मानम् आत्मन्येवावत् पश्यन्नात्मनि तुष्यति. पश्यन्नात्मनि तुष्यति. This you practice, madam, again. Huh? Oh, okay, okay. Up to 18 you are perfect. Okay. After 18 you have to practice. Huh? Okay. You can chant next week. Okay. Dhanyawad. Thank you, ma. Thank you very much. Huh? All the best. Thank you. You tried, really you have tried. Thank you. It's not easy to memorize. Huh? No. Try, ma. Thank you very much. Huh? Dhanyawad. Yeah.